नमस्कारः। तर्कशास्त्रस्य अध्ययनक्रमेऽस्मिन् भवतां समेषां पुनरेकवारं स्वागतम्। मित्राणि, तर्कशास्त्रस्य अस्मिन् आदिमे अध्याये भवन्तः तर्कशास्त्रीय आधारभूतविषयाणां ज्ञानं प्राप्स्यन्ति। तत्र तर्कशास्त्रस्य इत्यस्य कः अभिप्रायः, तर्क इत्यनेन किम् अवगम्यते, कः आधारभूतः ग्रन्थः, किञ्च कति पदार्थाः, यथा सप्तपदार्थाः तर्कशास्त्रे कथ्यन्ते, नवगुणाः, अथ च तदतिरिच्य किं लक्ष्यं, किं च लक्षणं, का च लक्ष्यता, अथ च तदतिरिच्य बहूनां पारिभाषिकशब्दानां विषयेपि ज्ञानं भवन्तः प्राप्स्यन्ति। तर्हि आगच्छन्तु पाठममुं पठामः। मित्राणि, तर्कशास्त्रस्य आधारभूतदर्शनं वर्तते न्यायवैशेषिकदर्शनञ्च। तर्हि आदौ अस्मिन् विषये एव चर्चां कुर्मः। न्यायशास्त्रं विचारशास्त्रं वादशास्त्रं वर्तते, यस्मिन् प्रमाणस्य प्रधानता अस्ति। एवं प्रमाणप्रमेयादि षोडशपदार्थानां प्रतिपादनम् अत्र क्रियते। अस्य न्यायशास्त्रस्य प्रणेता गौतममुनिः तथा वैशेषिकस्य प्रणेता कणादमुनिः वर्तते। यद् वैशेषिकं तत्तु प्रमेयप्रधानं शास्त्रं भवति, यस्मिन् द्रव्यगुणादिपदार्थानां नाम प्रमेयानां प्रतिपादनं क्रियते। भवद्भिः इदम् अवधेयं यत् प्रमाणं विना प्रमेयस्य सिद्धिर्न भवितुमर्हति। किन्तु इदमपि वर्तते यत् प्रमेयं विना तु प्रमाणमपि निरर्थकम्। इत्थम् उभेपि न्यायवैशेषिकदर्शने अन्योन्याश्रिते स्तः इति वक्तुं शक्यते। अत एव उभयोः युगलत्वेन प्रसिद्धिर्वर्तते। तत्र न्यायवैशेषिकदर्शनयोः यः आधारभूतः ग्रन्थः भवति सः तु वर्तते तर्कसङ्ग्रहः इति। अयं न्यायवैशेषिकेति दर्शनद्वयस्य सम्मिलितरूपः लघुकायः अत्युपयोगी प्रतिनिधिग्रन्थोऽस्ति। तथा हि उक्तं वर्तते, कणादन्यायमतयोः बालव्युत्पत्तिसिद्धये अन्नं भट्टेन विदुषा रचितस्तर्कसङ्ग्रहः इति। कणादस्य यत् वैशेषिकं ग्रन्थं वैशेषिकदर्शनं तत्, अथ च जैमिनेः न्यायदर्शनम् इति उभयोः दर्शनयोः सिद्धान्ताः नियमाः अन्नं भट्टेन विदुषा बालानां व्युत्पत्तिज्ञानाय तयोः दर्शनयोः मतानि आश्रित्य अयं तर्कसङ्ग्रहः इत्याख्यः ग्रन्थः विरचितः इति भावः। योऽयं तर्कसङ्ग्रहस्य प्रणेता वर्तते अन्नं भट्टः, सः तु तैलङ्गब्राह्मणः आसीत्। अस्य कालः 17 शताब्द्याः उत्तरार्धः स्वीक्रियते। अस्य पितुर्नाम तु अद्वैताचार्य तिरुमलः आसीत्। न्यायशास्त्रे अस्य अप्रतिमपाण्डित्यम् आसीत्। तर्कसङ्ग्रहोपरि अस्य दीपिका नाम्नी टीकापि वर्तते। योऽयं तर्कसङ्ग्रहः सः यथा मया पूर्वम् उदीरितं यत् न्यायवैशेषिकमतसमन्वयकः वर्तते। कथमिति चेत् तर्कसङ्ग्रहः वैशेषिकाभिमतसप्तपदार्थान् प्रतिपादयति। एवं न्यायशास्त्रान्तर्गत षोडशपदार्थानां सप्तस्वेव अन्तर्भावमपि मनुते। तथा हि तर्कसङ्ग्रहे सर्वेषां पदार्थानां यथा यथमुक्तेषु अन्तर्भावात् सप्तैव पदार्थाः इति। किञ्च षोडशपदार्थानां सप्तसु अन्तर्भावः सारल्यसङ्क्षेपकारणादेव कृतं विद्यते। किन्तु प्रमाणविषये तर्कसङ्ग्रहकारेण न्यायशास्त्राभिमतमेव स्वीकृत्य प्रत्यक्ष, अनुमान, उपमान, शब्देति 4 प्रमाणानि स्वीकृतानि, न तु वैशेषिकमतानुगुणं प्रमाणद्वयमिति। इत्थं वक्तुं शक्यते यत् तर्कसङ्ग्रहे प्रमेयविषये वैशेषिकमतं तथा प्रमाणविषये न्यायमतम् अङ्गीकृतमस्ति। तर्कसङ्ग्रहः इति पदस्य व्युत्पत्तिः। तर्क्यन्ते प्रमितिविषयीक्रियन्ते इति तर्काः। प्रमितिविषयीक्रियन्ते अर्थात् प्रमितेः ज्ञानस्य विषयत्वेन स्वीक्रियन्ते इति। तर्हि
जिज्ञासा भवति यत् के ते ज्ञानस्य विषयाः, तदुच्यते द्रव्यादिपदार्थाः इति। अतः तेषां द्रव्यादिपदार्थानां संग्रहः यस्मिन् सः ग्रन्थः तर्कसंग्रहः इति। संग्रहः अर्थात् संक्षेपेण उद्देशलक्षणपरीक्षा इति। वस्तुतः नाममात्रेण वस्तुसङ्कीर्तनम् उद्देशः इति, यथा द्रव्यं गुणः इति नाम स्वीक्रियते। असाधारणधर्मो लक्षणं, यथा गन्धवत्वं पृथिव्याः। लक्षितस्य लक्षणं संभवति वा न वा इति परीक्षा संभावना। परीक्षा अर्थात परितः ईक्षा, ईक्षणं वा। इदं कथं सम्पाद्यते? तदुच्यते ऊहापोह प्रमाणैः। अनेन लक्षणपुरस्सरं कस्यचित् पदार्थविशेषस्य निर्धारणं निश्चयो वा परीक्षा इति वक्तुं शक्यते। अत्र उद्देशस्य पक्षज्ञानमेव फलम्। अथ च लक्षणस्य इतरभेदज्ञानं लक्षणे दोषपरिहारः परीक्षायाः फलम्। तर्हि मित्राणि, सम्प्रति पदार्थविषये ज्ञानं कुर्मः। पदार्थः, पदस्य अर्थः पदार्थः, अर्थः अर्थात् अभिधेयः। इत्थं पदार्थः अर्थात् पदस्य अभिधेयः। अभिधेयः नाम अभिधायाः विषयः। अभिधा अर्थात् संकेतः। तर्हि पदस्य संकेतस्य विषयः पदार्थः। इत्थं यस्मिन् अर्थे कस्यचित् पदस्य संकेतः भवति सः अभिधेयः पदार्थः वा इति कथ्यते। पदार्थाः कति कानि च तेषां नामानि? तदुच्यते द्रव्य गुण सामान्य विशेष समवाय अभावाः इति सप्तपदार्थाः। एतेषु पदार्थेषु 6 भावपदार्थाः, किञ्च अन्तिमः यः सप्तमः सः तु अभावः निषेधविषयकबुद्धेर्विषयोऽस्ति। मित्राणि, द्रव्याणि तु 9 परिगणितानि सन्ति तर्कशास्त्रे। कानि तानि? पृथिवी, अप्, तेजो, वायु, काल, दिक्, आत्म, मनांसि इति 9। ननु तमसः दशमद्रव्यस्य विद्यमानत्वात् कथं 9 द्रव्याणि इति जिज्ञासा जागर्ति। मित्राणि, जिज्ञासा अस्माभिः उपस्थापिता यत् द्रव्येषु कथं तमसः अन्तर्भावः न क्रियते। तत्र उच्यते तमः खलु चलं नीलं परापरविभागवत् प्रसिद्धद्रव्यवैधर्म्यान् नवभ्यो भेत्तुमर्हति। अर्थात् तमसः द्रव्ये अन्तर्भावं कर्तुं शक्यते इति प्रतिपादयन् तर्कयति पूर्वपक्षी यत् नीलः अन्धकारश्चलति इत्यादि प्रतीतयः अपि न बाधिताः भवन्ति। अतः नीलत्वात् चलनत्वाच्च गुणक्रिययोः आश्रयीभूतस्य तमसः द्रव्यत्वं सिद्ध्यति। अत्र स्वमतं दृढयन् पूर्वपक्षी वक्ति यत् नीलरूपयुक्तत्वात् तमसः आकाश काल दिक् आत्मा मनस्सु पूर्वोक्तद्रव्येषु अन्तर्भावः न भवितुं शक्नोति। किञ्च स्पर्शसततगत्योः अभावात् वायौ अपि तमसः ग्रहणं न स्यात्। अथ च भास्वररूप उष्णस्पर्शाभ्यां राहित्यात् तेजसि अपि अस्य गणना न जातु संभावि। अथ च शैत्यादि स्पर्शाभावात् जलेपि तमसः नान्तर्भावः। किञ्च गन्धस्पर्शाभावात् पृथिव्यामपि अस्य अन्तर्भावः न भवेत्। एतैः कारणैः तमः पूर्वोक्तनवद्रव्येषु भिन्नं दशमं द्रव्यम् इति पूर्वपक्षः। तथापि इदं मतं न समुचितं यत् तमसः द्रव्यं भवेत् इति। यतोहि तमः अंधकारो वा तेजसः अभावरूपमेव। आलोकाभावः एव अंधकारः। द्रव्यस्य तु किमपि रूपं भवेत्, किन्तु आलोकाभाववत् अंधकारः द्रव्यं नास्ति तस्य रूपाभावात्। कथमिदं वक्तुं शक्यते? यतोहि कस्यचिदपि द्रव्यस्य दर्शनाय बाह्यालोकः नितराम् अपेक्षितः भवति।
किंतु बाह्यालोकसत्त्वे अस्य तमसः अभावः एवं आलोकाभावे अस्य प्रवृत्तिः अर्थात नेत्राभ्यां प्रकाशाभावत्वेन अस्य ग्रहणम् अवबोधो वा। अतएव समादधति आचार्यः यत् तेजसः सामान्याभाव एव अंधकारः न तु भिन्नं किमपि द्रव्यविशेषम्। इत्थं तमसः नीलत्व चलनत्वादि प्रतीतयः तत्संबंधी भ्रान्तयः एव। सम्प्रति लक्ष्य लक्षण स्वरूप विमर्शनं कुर्मः। कस्यचिदपि वस्तुनः पूर्णपरिचयः तल्लक्षणेनैव प्राप्यते खलु। यल्लक्ष्यते तल्लक्ष्यम् इति अनया व्याख्यया यद् वस्तु लक्षितं भवति अर्थात् लक्षणेन यद् वस्तु अवगम्यते तत् लक्ष्यम् इति। यथा गन्धवत्वम् इति लक्षणं, तेन लक्षणेन लक्षितं किं? पृथिवी, अतः पृथिवी लक्ष्यम् अभवत्। तथैव गोः सास्नादिमत्वम् इति लक्षणम्। अथ प्रत्येकस्मिन् लक्ष्ये एकं लक्ष्यता इति धर्म विद्यते। तर्हि का नाम लक्ष्यता? लक्ष्यस्य भावः धर्म एव लक्ष्यता इति। तद्धर्मं विना तद्वस्तु लक्ष्यमेव न स्यात्। अर्थात् लक्ष्यतां विना लक्ष्यमेव न जातु संभावे, अथवा लक्ष्यं भवितुं योग्यता एव लक्ष्यता। सा तु प्रत्येकस्मिन् पदार्थे भवति। यतो हि लक्षणविरहितः न कोऽपि पदार्थो भवेत् खलु। अनेन इदं वक्तुं शक्यते यत् लक्ष्यता प्रत्येकस्मिन् पदार्थे तन्निष्ठः स्वाभाविकः धर्मः, यथा पृथिव्यां लक्ष्यता। अथ च लक्ष्यता सह अपरोपि धर्मः लक्ष्ये भवति, सः लक्ष्यतावच्छेदकः इति उच्यते। लक्ष्यतायाः लक्ष्यत्वस्य वा अवच्छेदकः एव लक्ष्यतावच्छेदकः इति। तर्हि कोऽयम् अवच्छेदकः लक्ष्यतायाः? एतज्ज्ञानात् प्राक् इदं ज्ञेयं यत् अवच्छेदकस्य कोऽर्थः। अवच्छेदकः अर्थात् भेदकः, व्यावर्तकः, विशेषणं वा। भेदम् अर्थात् अंतरं करोति यः सः भेदकः, यः व्यावर्तयति सः व्यावर्तकः। लक्ष्यभूतात् इतराणां पृथक्करणमेव व्यावर्तनम्, इतरव्यावर्तक एव विशेषणम्। अनेन यः धर्मः पदार्थलक्ष्यतायाः इतरपदार्थे विद्यमानलक्ष्यत्वात् भेदं करोति, अथवा येन धर्मेण पदार्थलक्ष्यत्वात् इतरपदार्थलक्ष्यत्वस्य व्यावर्तनं भवति, सः भवति अवच्छेदकः। यथा पृथिवीत्वम् इति पृथिव्याः लक्ष्यतावच्छेदकः, जलत्वम् इति जलस्य लक्ष्यतावच्छेदकः। एतज्भेदज्ञानं जलत्व पृथिवीत्वादिना लक्ष्यतावच्छेदकेनैव भवति। यः लक्ष्यभूतपदार्थः अन्येभ्यः पृथक् क्रियते सः अवच्छेद्यः, यथा पृथिवी। या पदार्थनिष्ठा लक्ष्यता इतरपदार्थनिष्ठलक्ष्यतातः पृथक् क्रियते सा एव अवच्छिन्ना इति। यथा पृथिवीनिष्ठा लक्ष्यता पृथ्वीत्वावच्छिन्ना, एवं जले विद्यमाना लक्ष्यता जलत्वावच्छिन्ना इति। मित्राणि, एतावता लक्ष्यता लक्ष्यतावच्छेदकयोर्विषये ज्ञानं भवद्भिः अर्जितं। सम्प्रति लक्षणस्य विषये ज्ञानं कुर्मः। किं नाम लक्षणं? वस्तुतः लक्षणे काचित् असाधारणता भवति। यतो हि लक्षणस्य लक्षणं वर्तते असाधारणधर्मः लक्षणम् इति। अत्र जिज्ञासते यत् धर्मे असाधारणता का, अथवा केयम् असाधारणता या लक्षणस्य लक्ष्यत्वं निर्धारयति इति। असाधारणता अर्थात् लक्ष्यतावच्छेदकस्य समनियतत्वम् इति। समनियतस्य भावः समनियतत्वम्, अस्य अर्थद्वयं भवति। समानरूपेण अर्थात् न न्यूनाधिकेन नियतस्य अर्थात् स्थितेः भावः इति समनियतत्वम्। अथ च तर्कशास्त्रे यः यस्य व्याप्यः सन् व्यापकोऽपि भवति सः तस्य समनियत इति उच्यते।
तदनुसारेण लक्ष्यतावच्छेदकस्य समनीयतः अर्थात यह धर्मः लक्ष्यतावच्छेदकस्य व्याप्यः अपि स्यात् व्यापकोऽपि सः समनीयत इति तस्य धर्मणः समनीयतत्वम् इति। तदेव लक्षणं यत् लक्ष्यतावच्छेदकस्य व्याप्यमपि स्यात् व्यापकमपि। अर्थात यत्र यत्र लक्ष्यतावच्छेदकः तत्र तत्र लक्षणम् एवं यत्र यत्र लक्षणं तत्र तत्र लक्ष्यतावच्छेदकः। इयमेव लक्षणस्य असाधारणता। यथा गन्धवत्वं पृथिव्याः लक्षणं तथा पृथिवीत्वं लक्ष्यतावच्छेदकः इति। यत्र यत्र गन्धवत्वं तत्र तत्र पृथिवीत्वम् एवं यत्र यत्र पृथिवीत्वं तत्र तत्र गन्धवत्वम्। इदमेव गन्धवत्वम् इति लक्षणस्य समनीयतत्वम्। प्रत्येकस्मिन् पार्थिवपदार्थे गन्धं तु भवत्येव। इत्थं गन्धवत्वं पृथिवीत्वस्य व्यापकं धर्म। अथ च पार्थिवपदार्थम् अतिरिच्य अन्येषु जलीयादिपदार्थेषु गन्धं नास्ति, अतः गन्धवत्वं पृथिवीत्वस्य व्याप्यमपि भवति। इत्थं लक्ष्यतावच्छेदकस्य पृथिवीत्वस्य समनीयतत्वं लक्षणीकृते गन्धवत्वे वर्तते, अतः गन्धवत्वं पृथिव्याः असाधारणधर्म लक्षणञ्च सिद्ध्यति। मित्राणि, एतावता लक्षणस्य स्वरूपमपि भवद्भिः अधीतम्। सम्प्रति लक्षणनिरूपणे केचन दोषाः अपि गण्यन्ते, तद्विषये ज्ञानं कुर्मः। तत्र आदौ अव्याप्तिदोषः। अव्याप्तिश्च लक्ष्यैकदेशावृत्तित्वम्। लक्ष्यैकदेशावृत्तित्वम् अर्थात् किम्? लक्ष्यस्य एकस्मिन् भागे लक्षणस्य समन्वयनं स्यात् अपरस्मिन् न। इत्थं लक्षणं लक्ष्ये पूर्णतया समन्वितं न भवेत् तर्हि अयमेव अव्याप्तिदोषः। अथवा बहुषु लक्ष्येषु मध्ये केषुचित् लक्षणं समन्वितं न भवेत्। यथा गोः कपिलत्वम् अर्थात् कपिलरूपवत्वम् इति लक्षणम्। यदि इदं लक्षणं क्रियते तर्हि कपिलरूपवान् पशुः गोजातीयः इति फलितार्थः, यत् व्यवहारे न सर्वथा प्रत्यक्षीक्रियते। किमर्थं? यतोहि लक्षणीकृतं कपिलरूपं केषुचित् गोजातीयपशुषु उपलभ्यते, न तु समेषु। अस्यां स्थितौ लक्ष्यभूतेषु कृष्ण रक्त नीलप्रभृति विविधवर्णीय गोषु इदं लक्षणं कपिलत्वं न संघटते। अनेन गोजातीयपशूनां परिच्छेदकत्वेन परिचायकरूपेण उपस्थापितं कपिलत्वम् इति लक्षणं न साधु। कथं? तस्य अव्याप्तिग्रस्तत्वात्। अस्माद्धेतोः कपिलत्वं गोः लक्षणं न। अपरः दोषः भवति अतिव्याप्तिः इति। अतिव्याप्तिश्च लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वम्। यम् आलक्ष्य लक्षणं न कृतं तस्मिन् अलक्ष्यभूते अपि यदि लक्षणस्य प्रवृत्तिर्भवेत्, अर्थात् यदा केवलं लक्ष्येण सह न अपि तु अलक्ष्येण सह अपि लक्षणस्य समन्वयनं स्यात्, तदा अयम् अतिव्याप्तिदोषः। तदा विहितं लक्षणम् अतिव्याप्तिदोषसमन्वितञ्च भवति। यथा गोः शृङ्गित्वम् इति। यदिदं लक्षणं तत् न समीचीनं। किमर्थं? तस्य अतिव्याप्तिग्रस्तत्वात्। कथं? यतोहि यद्यपि सर्वे गावः शृङ्गिणः भवन्ति, तथापि गोभिः सह अज महिष हरिणादयोपि अलक्ष्यभूताः शृङ्गयुताः भवन्ति। तेन तेष्वपि इदं लक्षणं संगच्छते। अतः लक्षणं स्वलक्ष्यस्य परिधिम् अतिक्राम्य अलक्ष्यभूतेषु अपि समन्वितं भवति। इत्थं गा अतिरिच्य अन्येष्वपि जन्तुषु घटितत्वात् शृङ्गित्वं गोः लक्षणं न भवितुमर्हति। तृतीयः यः दोषः भवति सः असम्भव इत्याख्यः। असम्भवश्च लक्ष्यमात्रावृत्तित्वम्। लक्ष्यमात्रावृत्तित्वम् अर्थात् लक्ष्ये लक्षणस्य प्रवृत्तिर्न भवेत्, अथवा
एकमपि लक्ष्यं लक्षिणाक्रान्तं न स्यात् तर्हि अयमेव असम्भवदोषः। यथा एकशफवत्वम् इति। अश्वेषु इदं लक्षणं घटते न तु गोषु, यतोहि गोजातीयेषु एकस्मिन्नपि इदं लक्षणं समन्वितं न भवति। अतः अस्य निर्वाचनस्य असम्भवदोषग्रस्तत्वात् नेदं गोः लक्षणम् इति। तर्हि इयं प्रतिपित्सा यत् गोः तत् किं लक्षणं साधु, तदुच्यते गोः सास्नादिमत्वम् इति लक्षणं दोषत्रयशून्यम्, अतः साधु वर्तते। सास्ना भवति गलकम्बलः। इयं सास्ना गोजातीयपशुः प्रत्येकस्मिन् वरीवर्ति। अतः गोजातीयपशूनां परिचयार्थम् उपन्यस्तं सास्नावत्वं लक्षणं दोषत्रयविरहितत्वात् नितरां साधु सिद्ध्यति। मित्राणि, एतावता लक्ष्य लक्ष्यता लक्ष्यतावच्छेदक लक्षणादि विषये भवद्भिः ज्ञानं लब्धं। सम्प्रति केचन पारिभाषिकशब्दानामपि ज्ञानं कुर्वन्तु भवन्तः। किमर्थं? यतोहि एते पारिभाषिकशब्दाः प्रतिपदं तर्कशास्त्रे उपयुज्यन्ते। तर्हि एतेषां यदा ज्ञानं भवति तर्हि शास्त्राध्ययने सारल्यं भवति। तर्हि आगच्छतु पठामः तावत् पारिभाषिकशब्दान्। भूतम् इति बाह्येन्द्रियैः ग्राह्यं किमपि विशिष्टं गुणं यस्मिन् द्रव्ये भवति तद् भूतम् इति। पञ्चभूतानि सन्ति: पृथिवी, जलं, तेजः, वायुः, आकाशञ्च। तत्र तयोः तत्तद् भूतस्य अग्रे तेषां लक्षणादिकं लिखितं वर्तते। पृथिवी अस्य लक्षणं किं? गन्धवत्वं। घ्राणेन्द्रियेण अनुभूयते, ग्राह्यते, अतः गन्धगुणवती पृथिवी इति। तथैव जलम् अस्य लक्षणं किं? शीतस्पर्शवत्वं। केन ग्राह्यते? रसनेन्द्रियेण, अतः रसगुणकं जलम् इति। तेजः उष्णस्पर्शवत्वम् इति अस्य लक्षणं। केन ग्राह्यते? चक्षुरिन्द्रियेण, अतः रूपगुणकं तेजः इति। वायुः अस्य लक्षणं किं? रूपरहितस्पर्शवत्वं। त्वगिन्द्रियेण अस्य ग्रहणं भवति। अथ च स्पर्शगुणकः वायुः इति लक्षणम्। अथ च आकाशम् अस्य लक्षणं किं? शब्दगुणवत्वं। केन इन्द्रियेण? कर्णेन्द्रियेण, अतः शब्दगुणकम् आकाशम् इति। तदतिरिच्य मूर्तम् इति अपरः शब्दः। वस्तुतः क्रियाशीलद्रव्यम् एव मूर्तम् इति उच्यते। मूर्तद्रव्याणि पञ्च सन्ति। यानि भूतानि तानि एव मूर्तसंज्ञकानि अवगन्तव्यानि। वृत्तिः, वृत्तिः अर्थात् वर्तनं। घटे वृत्तिः वर्तनं कस्य? घटधर्मस्य, घटत्वस्य वा, अतः घटवृत्तिधर्मः घटत्वम् इति। प्रकारः, प्रकारः अर्थात् विशेषणं। घटत्वप्रकारक अनुभवः अर्थात् घटत्वं प्रकारः विशेषणं वा यत्र तादृशः अनुभवः ज्ञानं वा घटत्वप्रकारक अनुभवः ज्ञानं वा। प्रकारता, प्रकारस्य भावः प्रकारता। प्रकारे विशेषणे विद्यमानधर्मः प्रकारता इति। प्रतियोगिता, यस्य अभावः सः प्रतियोगी तथा तस्य भावः प्रतियोगिता इति निगद्यते। यथा घटाभावस्य प्रतियोगी घटः। निष्ठा, निष्ठा इत्यस्य अर्थः भवति स्थितिः इति। तथैव निष्ठ अर्थात् स्थित। यथा घटनिष्ठकार्यता, कपालनिष्ठकारणता इति घटे निष्ठा, घटे स्थितिर्यस्य सः घटनिष्ठो धर्मः। कपाले निष्ठा यस्याः सा कपालनिष्ठा कारणता। निरूप्य निरूपक भावः, यः निरूपयति सः निरूपकः, यस्य निरूपणं क्रियते सः निरूप्य इति। तर्कशास्त्रे निरूप्य निरूपक भावः सम्बन्धरूपेण अतिप्रचलितः अस्ति। यथा कार्यता कारणतयोः परस्परं निरूप्य निरूपक भावसम्बन्धः भवति।
उदाहरणार्थं घटत्वं कार्यता एवं कपालद्वयसंयोगः कारणं यस्य भावः कारणता इति। अयं निरूप्यनिरूपकभावः विवक्षाधीनः भवति। अर्थात कदाचित् कार्यता निरूपिता कारणता भवितुमर्हति, तर्हि क्वचित् कारणता निरूपिता कार्यता अपि भवितुं शक्नोति। आधारता आधेयतयोरपि अयं निरूप्यनिरूपकभावसम्बन्धः भवति। सहचारः साहचर्यनियमः सहचार इति आचक्षते। अयं द्विविधः अन्वयसहचारः व्यतिरेकसहचारश्च। तत्सत्त्वे तत्सत्त्वम् अन्वयसहचारः, तदभावे तदभावः व्यतिरेकसहचारः। व्यभिचारः साहचर्यात् विरुद्धनियमः व्यभिचारः इति कथ्यते। तत्सत्त्वे तदभावः अन्वयव्यभिचारः एवं तदभावे तत्सत्त्वं व्यतिरेकव्यभिचारः इति। युतसिद्धाः ते पदार्थाः युतसिद्धाः इति कथ्यन्ते ये पृथक् सिद्धाः भवन्ति, अर्थात् स्वस्य सिद्ध्यर्थं सत्तायै अवस्थितये वा अन्येषु अवलम्बिताः न भवन्ति। इत्थं स्वतन्त्रसिद्धाः पदार्थाः युतसिद्धाः इति संज्ञया व्यवह्रियन्ते। घटः पटः इति युतसिद्धपदार्थाः। अयुतसिद्धाः अपृथक्सिद्धपदार्थाः अयुतसिद्धाः इति अभिधीयन्ते। अर्थात ययोः पदार्थयोर्मध्ये अन्यतरः स्वस्य नाशं यावत् परस्परम् आश्रितः भवति तौ पदार्थौ अयुतसिद्धौ भवतः, यथा गुणगुणी, क्रिया क्रियावान्, जाति व्यक्ति इत्यादि। एते अयुतसिद्धाः पदार्थाः भवन्ति। मित्राणि, इत्थं भवद्भिः अस्मिन् प्रथमे अध्याये तर्कशास्त्रस्य आधारभूतविषयाः अधीताः। तत्र आदौ भवद्भिः तर्कस्य विषये ज्ञानं कृतं। तर्क इति पदस्य विषये, तर्क्यन्ते प्रमितिविषये विषयीक्रियन्ते इति तर्काः। पुनश्च तर्कशास्त्रस्य यः आधारभूतः ग्रन्थः वर्तते तर्कसङ्ग्रहः इति, तस्य विषयेपि ज्ञानं लब्धं भवद्भिः। यत् अस्य ग्रन्थस्य प्रणेता अन्नंभट्टः, यः तैलङ्गब्राह्मणः आसीत्, तेन अन्नंभट्टेन न्यायवैशेषिकदर्शनयोः समन्वयरूपम् अयं ग्रन्थः निर्मितः। पुनः तदतिरिच्य भवद्भिः लक्ष्यविषये, लक्ष्यताविषये, यत् पदार्थे लक्ष्यता इति धर्मः भवति, लक्ष्यतावच्छेदकः इति उभौ धर्मौ पदार्थे तिष्ठतः। ततः प्राक् पदार्थविषयेपि भवता ज्ञानं लब्धं यत् सप्तपदार्थाः वर्तन्ते। पुनश्च नवद्रव्याणि इत्यपि भवता ज्ञानम् अर्जितं। ततः लक्षणस्य विषये ज्ञानं लब्धं यत् असाधारणधर्मो लक्षणम् इति। किञ्च लक्षणे दोषत्रयविषयेपि ज्ञानं भवता कृतं, यत् अव्याप्ति, अतिव्याप्ति, असम्भव इति त्रयः दोषाः भवन्ति लक्षणे। तदतिरिच्यैव तत्परिमार्ज्यैव लक्षणस्य स्थितिः भवितुमर्हति। ततः अन्ते भवद्भिः केचन पारिभाषिकशब्दानामपि ज्ञानं लब्धम्। इत्थं मन्ये अस्य पाठस्य अध्ययनेन भवद्भिः तर्कशास्त्रीय आधारभूतविषयाः स्फुटतराः अभूवन् इति।